अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः। परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी। सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा। स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया। तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः। गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा मृडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः। परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी। सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रेडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं। पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी। सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। अविश्रान्तं पत्युः गुणगणकथा म्रीडन जप जप पुष्पछाया तव जननि जिह्वा जयति स। यदग्रासीनाया स्फटिकदृशदा छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा।